ह्रीं मृगाक्षे स्वाहा ह्रीं मृगलोचनाय स्वाहा ह्रीं क्षेत्रपालाय स्वाहा ह्रीं वज्राय स्वाहा ह्रीं व्यापकाय स्वाहा ह्रीं इंद्रचौराय स्वाहा ह्रीं इंद्रमूर्तये स्वाहा ह्रीं मोक्षाय स्वाहा ह्रीं कुष्माण्डाय स्वाहा ह्रीं वरुणाय स्वाहा ह्रीं बटुकाय स्वाहा ह्रीं विमुक्ताय स्वाहा ह्रीं लिप्तकायाय स्वाहा ह्रीं लीलाकाय स्वाहा ह्रीं एकदंष्ट्राय स्वाहा ह्रीं ऐरावताय स्वाहा ह्रीं ओषधिघ्नाय स्वाहा ह्रीं बंधनाय स्वाहा ह्रीं दिव्यकाय स्वाहा ह्रीं कमलाय स्वाहा ह्रीं भीषणाय स्वाहा ह्रीं गवयाय स्वाहा ह्रीं घंटाय स्वाहा ह्रीं मालाय स्वाहा ह्रीं मणवे स्वाहा ह्रीं चंद्रवारणाय स्वाहा ह्रीं पटाटोपाय स्वाहा ह्रीं जटायाय स्वाहा ह्रीं प्रतवे स्वाहा ह्रीं घंटाश्वराय स्वाहा ह्रीं विटंकाय स्वाहा ह्रीं मणिमानाय स्वाहा ह्रीं गणमंडवे स्वाहा ह्रीं डामराय स्वाहा ह्रीं ढुंडिगणनाय स्वाहा ह्रीं स्थविराय स्वाहा ह्रीं धन्तुराय स्वाहा ह्रीं गन्धाय स्वाहा ह्रीं नागकर्णाय स्वाहा ह्रीं महाबलाय स्वाहा ह्रीं भेदकाराय स्वाहा ह्रीं चीकराय स्वाहा ह्रीं सिंहाय स्वाहा ह्रीं मृगाय स्वाहा ह्रीं यक्षाय स्वाहा ह्रीं मेघवाहनाय स्वाहा ह्रीं तीक्ष्णुष्टाय स्वाहा ह्रीं अनलाय स्वाहा ह्रीं शुक्लगंधाय स्वाहा ह्रीं सुधालाभाय स्वाहा ह्रीं बर्बरकाय स्वाहा ह्रीं भवनाय स्वाहा ह्रीं पावनाय स्वाहा इति क्षेत्रपालदेवता स्वाहा ह्रीं अग्निवायुसूर्ये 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 स्वाहा इति व्याहृति होमः चको शांति पृथिवी शांति राव शांति रोगदय शांति वनस्पतय शांति विश्वे देवाः शांति ब्रह्म शांति सर्वभू शांति शांतिरेव शांति साम शांतिरेति स्वाहा ओम द्यौः शांतिरन्तरिक्षको शांति पृथिवी शांति राव शांति रोगदय शांति वनस्पतय शांति विश्वे देवाः शांति ब्रह्म शांति शांतिरेव शांति साम शांतिरेति स्वाहा ओम द्यौः शांतिरन्तरिक्षको शांति पृथिवी शांति राव शांति रोगदय शांति वनस्पतय शांति विश्वे देवाः शांति ब्रह्म शांति शांति ब्रह्म शांति सर्वभू शांति शांतिरेव शांति साम शांतिरेति स्वाहा ओम द्यौः शांतिरन्तरिक्षको शांति पृथिवी शांति राव शांति रोगदय शांति विश्वे वनस्पतयः शांति विश्वे देवाः शांति ब्रह्म शांति सर्वभू शांति शांतिरेव शांति साम शांतिरेति स्वाहा ओम द्यौः शांतिरन्तरिक्षको शांति पृथिवी शांति राव शांति रोगदय शांति विश्वे देवाः शांति ब्रह्म शांति शांति ब्रह्म शांति शांतिरेव शांति साम शांतिरेति स्वाहा ओम द्यौः शांतिरन्तरिक्षको शांति पृथिवी शांति राव शांति रोगदय शांति वनस्पतयः शांति विश्वे देवाः शांति ब्रह्म शांति शांतिरेव शांति साम शांतिरेति स्वाहा ओम त्र्यंबकं सुगंधि पुष्टिवर्धनम् उर्वारुकं क्षमामृताः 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 स्वाहा स्वाहा ओम त्र्यंबकं सुगंधि पतिवेदनां वा उर्वारुकं ददातु मुक्षीयमामृतः स्वाहा
ओम त्र्यंबकं सुगंधिं पुष्टिवर्धनं उर्वारुकमिन्द्रां ओम त्र्यंबकं सुगंधिं प्रतिवेदनं उर्वारुकमिन्द्रां श्रीमामुतः स्वाहा ओम त्र्यंबकं सुगंधिं प्रतिवेदनं स्वाहा ओम त्र्यंबकं सुगंधिं प्रतिवेदनं उर्वारुकमिन्द्रां श्रीमामुतः स्वाहा ओम त्र्यंबकं सुगंधिं पुष्टिवर्धनं प्रतिवेदनं उर्वारुकमिन्द्रां श्रीमामुतः स्वाहा ओम त्र्यंबकं सुगंधिं प्रतिवेदनं उर्वारुकमिन्द्रां श्रीमामुतः स्वाहा ओम त्र्यंबकं सुगंधिं प्रतिवेदनं उर्वारुकमिन्द्रां श्रीमामुतः स्वाहा इति शान्ति पौष्टिको परिपालय देवी विश्वम् ओम महालक्ष्मी स्वाहा परिदिरेलो किं वर्णयाम तव रूपमचिन्तमेतत् किञ्चाति वीर्यमसुरक्षय कालिभूरि किञ्च हवेषु चरितानि तवाद्भुतानि सर्वे ओम महालक्ष्मी स्वाहा परिदिरेलो हेतु समस्त जगतां त्रिगुणापि दोषेर्नज्ञायते हरिहरादिभिरप्यपारा सर्वत्रयाखिलमिदं जगदं सबूत मौर्याकृता हि परमा प्रभृति सुमध्या ओम महालक्ष्मी स्वाहा यस्य परिदिलेलो यस्य समस्त सुरता समुदीरणेन तृप्तिं प्रयान्ति सकले सुमखेषु देवी स्वाहा शिवे पितृगणस्य च तृप्तिहेतु रुच्चार्यते तुमते भजने सदा च ओम महालक्ष्मी स्वाहा इति लक्ष्मी ओम परिधि पाणी जंची भरी लो हरिमध्ये जातिथितौ कर्ष्यमाण कर्मणि सांगता सिद्ध्यर्थं मम यजमानस्य गृहे आयु आरोग्य प्राप्तिपूर्वकं रोगादि उपद्रव शान्त्यर्थं भूत प्रेत पिशाचादि बाधा निवारणार्थं त्र्यंबकमिति मन्त्रेण भूगल होमहं करिष्ये गणानुति और मुक्षीय मामृतादो महारुद्राय स्वाहा एक वाटिया कोलिया आपको ना कोलिया ओम अद्यत्यादित्यो कर्ष्यमाण कर्मणि सांगता सिद्ध्यर्थं सर्वारिष्ट परिहारार्थं सर्वापत्शान्त्यर्थं मम यजमानस्य सर्वशत्रुबलक्षयार्थं सर्वबाधा इति मन्त्रेण सर्वहोमहं करिष्ये
सर्वादितो कर्षमाण कर्मणि सांगता सिद्ध्यर्थम सर्वारिष्ट परिहारार्थम सर्वापच्छान्त्यर्थम मम यजमानस्य सर्वशत्रु बलक्षयार्थम सर्वबाधा इति मंत्रेण सर्वभूम अहं करिष्ये छोड़ पाणी आ ओम शक्ति एकात्मा भी तो खाली शक्ति एकम आ ओम आंखों बंद રાખવાની હથેળી માં હથેળી નાશ પામે એના માટે અને આપણા અત્યારે જીવનના મોટા શત્રુ કહેવાય કે વ્યસન તો ઉપર કાંક વસ્તુ જો કોઈ પણ વસ્તુનું વ્યસન હોય તે વ્યસન બાજુમાંથી મૂકી દો ના મુકાય એમને એક અત્યારે કોઈ નથી તો નહીં પીએ એટલે નહીં પીએ મુકાય નહીં જીવાને તો મૂકો આંખો બંધ કરી દો ओम सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्य मत्मद्वैरी विनाशन स्वाहा नेत्रोदक स्पर्शः उदये स्वाहा આ બધું થોડું કસેડી દેવાનું ત્યાં કસેડી નાખો ઇદમ કનાય શ્રેષ્ઠ કૃતય નામઃ બસ અમારા દેવ્યા દોષવો પ્રણવિના પ્રતિરોધનાંતા વાગ્મી ગાઢ ભૂલગો સમજારુ દેયા તદમિદાં જગરાત્મસત્યા નિશેષ દેવ ગણશક્તિ સમોહ મૂર્ત્યા भगवती परमाहि देवी मुदिये मुदगी धराम्य भगवान सामना देवी त्रयी भगवती भव भावनाय वार्ता शिकार वैगता परमार्थ गौरी त्वमेव सति मौलिका प्रतिष्ठा परिपूर्णचारा इमानुगारि कनकोत्तम कांतिकांता आज्ञात्वतं करुणमातरुषा ददामि भद्रं विलोक्य सहसामयि जातुरे
विपुलं यदा भवति प्रसन्ना देवी सकलानि सदैव कर्मा ह्यत्यादृता श्रुति करोति लोकत्रयेऽपि फलदाननुदेवितेन श्रीभीतिमते सजान्त स्वस्त्रमतिमतीव शुभां ददाति दारिद्र्यदुःखभयहारिणि कात्वदान्या सर्वोपकारकरणाय सदार्थचित्ता विरहते जगदुपैति सुखं तथैते कुर्वन्तु नाम नर मतवेति नूनमहितान् विनिहन्ति देवी भवति प्रकरोति भस्मा सर्वासुरानरलोकान् प्रयान्ति विभवोऽपि तत्रभूता इत्सम्मतिर्भवति चैवपि तेति साध्वी शूलाग्रकान्ति निर्वहे खण्ड योग्याननं तव विलोकयतां तदेता समनं तव देवि श्रीलं रूपं तथैतदनुचिन्त्यमतुल्यमन्ये तदेव पराक्रमाण वैरेष्वपि दयात्महित्वा पञ्चशत्रुभयकार्यतिहारि कृत्रा वैयेव देवी वरदे भुवनत्रये धनिदेवी हत्वा भयमप्यपाता मतमाकमन्मदसुरारिव देवी पाहि कळगेन चाम्बिगी गण्डाध्वरेण नप्पाहे चापज्यानेश्वरे रक्षदक्षिणे रावणेनात्मशूलस्य उत्तरश्यान्तरे यानि रूपाणि त्रैलोके विचरन्ति यानि व्याप्यरघोराणि दैरसमान् रक्तधर्वरा शूलगदाधीने यानि दासानि तेऽम्बिके वल्लभसङ्गीनि दैरसमान् रक्षधर्वरा कुसुमैर्नन्दरौ धात्री तथा गन्धालेपनैर्दिव्ये धूपै प्रसाद सौखे समस्तान् प्रणतान् सुरान् युवारियतां त्रिदशा सर्वे यदन्मत्तोकं महेश्वरी सन्मदा तमनो हिंसेदा परमात्मस्यास्तु स्यातिमलानलोस्य वित्तोऽसि विभवैर्गणदारादिशं स्वप्रसन्नात्मां भवेथा सर्वदां निर्वाच इति प्रसादिता देवे जगतोऽर्थे तथात्मना भद्रकाली बभूवान्तर्हितान् तत्कथितं भूप सम्भूता सा जगत्रयहितैषि पुनश्च गौरदेहाचा समुद्भूताय का भवराय दुष्टदैत्यानां ददा शुम्भनिशुम्भयोः
वस्नेय विक्रीडाहायकमूर्जक्कुशतक्रतो इदम् अग्नये वैश्वानराय वस्वाम् बोल श्री आद्य शक्ति महादेवी क्षेत्रपालदानी अब वहाँ की बात नहीं हो वहाँ तक बता और दोनों लेके जाओ सुपर ध्यान रखो ओम विश्वेश्वरीं जगद्धात्रीं सिद्धि संहारकारिणीं निद्रां भगवतीं विष्णोरतुलां देशप्रभुर्मोवाच त्वं स्वाहा त्वं सदा त्वमेव सत्कारस्वरात्मिका सुधा त्वमक्षरे नित्येते धामात्रात्मिका सिद्धार्धमात्रा स्थिता नित्यायानुच्चारे विशेषता त्वमेव सन्ध्यां सावित्री त्वं देवी जन्निभरात्वयि तद्धारते विश्वमुखये तत्सृजते जगत्वयि तत्पाल्यते देवी त्वमस्यन्ते सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतरूपा ते जगतोस्य जगन्मये महाविद्या महामाया महामेघा महाश्रुति महामोहत्वति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च धारणा त्वं श्रेष्ठमेश्वरी त्वं ह्रीष्टं बुद्धिर्बोधलक्षणा लज्जाभूषितासुषितं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोराकटिनी चक्रिणी सशङ्खिनी चापिनी बाणभूषणी परिधायुधा सौम्या सौम्यतरा शेषा सौम्य वस्त्रसुन्दरी वनापनानां परमात्मेव परमेश्वरी यच्च किञ्चित् करिवस्तु सदसदाखिलात्मिके तस्य सर्वस्य आसक्तिसात्तं किं स्तूयते तदा यया त्वया देवसृष्टा जगत्पात्यते यो जगत्सोऽपि निद्रा ईशानेव च कारितस्य त्वदस्वां कस्तोऽपि शक्तिमान् भवेत् सातुमित्तं प्रभावे शरीरदारिणी संस्था मोहेतो दुरादशो सुरोमदुपेटवरुं प्रभो धञ्च जगत्स्वामि नियतमच्युतो लोको तस्य कृतामस्य हन्तुमेतो महासुरौ ॐ ईश्वरेण चान्यान्द्रेण च सगरेण च प्रातिसदेन च मीतश्च सम्मितश्च सवराः मातमरे वेलाया
તે દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. તે આદ્ય શક્તિની થાય. આરતી આદ્ય શક્તિની થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. મારી અમે લાવ્યા ગુલાબના ફૂલ. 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 ફૂલ રે પૂજન આદ્ય શક્તિના થાય. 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 દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. આરતી આદ્ય શક્તિની થાય. આરતી આદ્ય શક્તિની થાય. આરતી આદ્ય શક્તિની થાય. આરતી આદ્ય શક્તિની થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. મારી અમે લાવ્યા પૂજા પાનો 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 થાય. મારી તારી પૂજા કરીને આનંદ થાય. મારી તારી પૂજા કરીને આનંદ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ. આરતી આદ્ય શક્તિ મની થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. મારી અમે લાવ્યા પ્રસાદનો થાય. મારી અમે લાવ્યા પ્રસાદનો થાય. આદ્ય શક્તિ લાવ્યા પ્રસાદીનો થાય. આદ્ય શક્તિ લાવ્યા પ્રસાદીનો થાય. મારી તમે જમો તો આનંદ થાય. મારી તમે જમો તો આનંદ થાય. મારી તમે આરોગો તો આનંદ થાય. મારી તમે આરોગો તો આનંદ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. દીવડા જગમગ જગમગ થાય. મારી તારા બાળક તારા ગુણ ગાય. મારી તારા બાળક તારા ગુણ ગાય. મારી તારા બાળક તારા ગુણ ગાય. મારી એની મારી એની ભૂલ કરજો. દીવડા
जलेन प्रदक्षिणीकृत्य आरती में पानी थी दारा बड़ी आपी देजो यानि कानि च पापानि जन्मान्तकृतानि च तानि सर्वाणि नश्यन्तु दक्षिणां पदे पदे। माता जी ने हाथे थी आरती आपी देजो हस्ते देव्याभिवंदनम देव्याभिवंदनम देव्याभिवंदनम। પછી પોતે આરતી લઈ લેવાની હસ્તે સ્વાત્મ કલ્યાણાર્થે આત્માભિવંદનમ। છેલ્લી આરતી છે ખાલી ન લેવાય। હાથમાં ફૂલ ચોખા રાખજો। ફૂલ ચોખા લઈ લેજો। આરતી લાવો, આરતી લાવો, આરતી લાવો। આરતી છે ફેરવા આપી દો। जन्न भजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देवनागं महिमानः सचन्त यत्र पुरवे साध्याः सन्ति देवाः। ॐ याचा ब्रह्मदिनी यामाय सोनमूलिनी यादोम्रेक्षण चण्डमुण्डमतिनी या रक्तबीजासिनी शक्ति शुम्भ निशुम्भ दैत्यदलिनी या सिद्धलक्ष्मी परा सा देवी नवकोटिशक्ति सहिता मां पातु विश्वेश्वरीं जगज्जननी आद्यशक्ति देवी नमो नमः। चरणकमलयोः पुष्पांजलिं समर्पयामि। બે હાથ જોડી માતાજીની પ્રાર્થના કરવાની છે। બે હાથ જોડી આંખો બંધ કરી અને એકદમ ભાવથી વિવાદે વિસારે પ્રમાદે પ્રવાસે જલે ચાનલે પર
ते अरण्ये शरण्ये सदा मां प्रपाहि गतिसां त्वमेव भवानि न तातु न बन्धु न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न वीर्या न मृत्युः ममैव गतिस्त्वं त्वमेव भवानि आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षमस्व परमेश्वरि मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवी परिपूर्णं ददतु मे मत्समः पातकीनास्ति पापाग्नि त्वत्समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु भगवती जगज्जननी आद्य शक्ति देव्यै नमो नमः प्रार्थना पूर्वकं नमस्कारान् समर्पयामि क्षमायाचयामि एक चमची पाणीની ભરી લેજો અનેન કૃતેન કર્મણિ સંગતા સિદ્ધ્યર્થમ શ્રી આદ્ય શક્તિ જગज्जननी જગદંबिकाः પ્રિયતાં નમઃ
राज पराजयने रिजाऊ जग जननी खोडल मां कमकारे खोडल मां कमकारे ओ मां खोडल मां कमकारे कोई राज पराजयने कोई राज पराजयने कोई राज पराजयने
કંકોતરી રે ચોટીલા મોકલો રે લોલ હે કેજો મારી ચામુંડ મને યાદ ગરબે રમવા આવજો રે લોલ હે કેજો મારી ચામુંડ મને યાદ ગરબે રમવા આવજો રે લોલ
मानो घर बोरे रमे राज ने दरबार रमतो भमतो रे આવ્યો માણીડાને આલી માણીડાને નાર તો સુતી હોય તો ઈ માને ઘર બેરે રૂડા ફૂલડા શણગાર માનો ઘર બોરે રમે રાજ ને દરબાર वो मैया मांगो तारी पास मारी पूरी कर जो आस वो मैया मांगो तारी पास मारी पूरी कर जो आस ई मैया मांगीने मांगो એટલો મારો અમર રાખો ને ચૂડી ચાંદ લો ओ मैया मांगो तारे पास मारी पूरी कर जो आस ए मैया मांगीने ओ मांगीने मांगो એટલો મારો અમર રાખો ને ચૂડી ચાંદ લો હું તો આવી તારે દ્વાર તું જો દડવાની દાતાર હું તો આવી તારે દ્વાર તું જો દડવાની દાતાર મારી જુગે રાખો મારી જોડજો મારો અમર રાખો ને ચૂડી ચાંદ લો એ મૈયા માંગો તારી પાસ મારી પૂરી કરજો આસ મૈયા માંગીને ઓ માંગીને માંગો એટલો મારો અમર રાખો ને ચૂડી ચાંદ લો હોય કન રાખે તું શણગાર વંદન કર